अर्जुन विषादयोगः श्रीमद्भगवद्गीता प्रथमोऽध्यायः। अर्जुन विषादयोगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समावेतायुयुत्सवः मामकः पाण्डवश्चैव किम कुर्वत सञ्जयः। धर्मक्षेत्रे कुरुक्षेत्रे समावेतायुयुत्सवः मामकः पाण्डवश्चैव किम कुर्वत सञ्जयः। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्य महतीं च मुं व्यूढं द्रुपदपुत्रेण तव शिष्येण धीमतः। अत्र शूरा महेश्वासाः भीमा अर्जुन समायुधिः युयुधानो विराटश्च द्रुपदश्च महारथः। ॐ नमो भगवते वासुदेवाय।